कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्। कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्।
कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्व पापघ्नं प्रणतोऽसिं दिवाकरम्
कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम्
कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम्
कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम संकाशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम
सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं तमोरि सर्वपापघ्नं प्रणतोऽसिं दिवाकरम् कुसुम सङ्काशं काश्यपेयं महधुतिं